श्री देवसेना अष्टोत्तर शतनामावलिः। ॐ पीताम्बर्यै नमः। ॐ देवसेनायै नमः। ॐ दिव्यायै नमः। ॐ उत्पलधारिण्यै नमः। ॐ अणिमायै नमः। ॐ महादेव्यै नमः। ॐ कराळिन्यै नमः। ॐ ज्वालनेत्रिण्यै नमः। ॐ महालक्ष्मी नमः। ॐ वाराह्यै नमः। ॐ ब्रह्मविद्यायै नमः। ॐ सरस्वत्यै नमः। ॐ उषायै नमः। ॐ प्रकृत्यै नमः। ॐ शिवायै नमः। ॐ सर्वाभरणभूषितायै नमः। ॐ शुभरूपायै नमः। ॐ शुभकर्यै नमः। ॐ प्रत्यूषायै नमः। ॐ महेश्वर्यै नमः। ॐ अचिन्त्यशक्त्यै नमः। ॐ अक्षोभ्यायै नमः। ॐ चन्द्रवर्णायै नमः। ॐ कलाधरायै नमः। ॐ पूर्णचन्द्रायै नमः। ॐ स्वरायै नमः। ॐ अक्षरायै नमः। ॐ इष्टसिद्धिप्रदायकायै नमः। ॐ मायाधारायै नमः। ॐ महामालिने नमः। ॐ प्रवाळवदनायै नमः। ॐ अनन्तायै नमः। ॐ इन्द्राण्यै नमः। ॐ इन्द्ररूपिण्यै नमः। ॐ इन्द्रशक्त्यै नमः। ॐ पारायण्यै नमः। ॐ लोकाध्यक्षायै नमः। ॐ सुराध्यक्षायै नमः। ॐ धर्माध्यक्षायै नमः। ॐ सुन्दर्यै नमः। ॐ सुजाकृतायै नमः। ॐ सुस्वप्नायै नमः। ॐ स्कन्दभार्यायै नमः। ॐ सत्प्रभायै नमः। ॐ ऐश्वर्यासनायै नमः। ॐ अनिन्दितायै नमः। ॐ कावेर्यै नमः। ॐ तुङ्गभद्रायै नमः। ॐ ईशानायै नमः। ॐ लोकमात्रे नमः। ॐ ओजसे नमः। ॐ तेजसे नमः। ॐ अघापहायै नमः। ॐ सज्जोजातायै नमः। ॐ स्वरूपायै नमः। ॐ योगिन्यै नमः। ॐ पापनाशिन्यै नमः। ॐ सुखासनायै नमः। ॐ सुखाकारायै नमः। ॐ महाछत्रायै नमः। ॐ पुरातन्यै नमः। ॐ वेदायै नमः। ॐ वेदसारायै नमः। ॐ वेदगर्भायै नमः। ॐ त्रयीमय्यै नमः। ॐ साम्राज्यायै नमः। ॐ सुधाकरायै नमः। ॐ काञ्चनायै नमः। ॐ हेमभूषणायै नमः। ॐ मूलाधिपायै नमः। ॐ पराशक्त्यै नमः। ॐ पुष्करायै नमः। ॐ सर्वतोमुख्यै नमः। ॐ देवसेनायै नमः। ॐ उमायै नमः। ॐ सुस्थन्यै नमः। ॐ पतिव्रतायै नमः। ॐ पार्वत्यै नमः। ॐ विशालाक्ष्यै नमः। ॐ हेमवत्यै नमः। ॐ सनातनायै नमः। ॐ बहुवर्णायै नमः। ॐ कोपवत्यै नमः। ॐ सर्वायै नमः। ॐ मङ्गलकारिण्यै नमः। ॐ अम्बायै नमः। ॐ गणाम्बायै नमः। ॐ विश्वाम्बायै नमः। ॐ सुन्दर्यै नमः। ॐ मनोन्मन्यै नमः। ॐ चामुण्डायै नमः। ॐ नायक्यै नमः। ॐ नागधारिण्यै नमः। ॐ स्वधायै नमः। ॐ विश्वतोमुख्यै नमः। ॐ सुराध्यक्षायै नमः। ॐ सुरेश्वर्यै नमः। ॐ गुणत्रयायै नमः। ॐ दयारूपिण्यै नमः। ॐ देवसेनायै नमः। ॐ अव्याधिकायै नमः। ॐ प्राणशक्त्यै नमः। ॐ परादेव्यै नमः। ॐ शरणागतरक्षणायै नमः। ॐ अशेषहृदयायै नमः। ॐ देव्यै नमः। ॐ सर्वेश्वर्यै नमः। ॐ सिद्धिदायै नमः। ॐ लक्ष्मी नमः। ॐ देवसेनायै नमः।